श्लोक नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धादानपुरुषः धर्मस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि ततमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेष्वस्थिता न च मस्तानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्नश्च भूतस्थो ममात्मा भूतभावना यथाकाशस्थितो नित्यं वायु सर्वत्र गोमहान् तथा सर्वाणि भूतानि मस्तानीति पदारय भूतानि कौन्तेय प्रकृतिं यान्ति मामिकं कल्पक्षये पुनस्तानि कल्पतौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्रामं विमं कृष्ण अवसं प्रकृतिर्वशात् न च मां तानि कर्माणि निबन्धन्ति धनञ्जय उदासीनवदासेन असक्तं तेषु कर्मसु मया दक्षेण प्रकृति सूर्यते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढा मानुषीं तनुमाश्रितं परं भावजानन्तो मम भूत्वमहेश्वरम् आशामोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता भजन्त अनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्त उपासते ज्ञानयज्ञेन चापन्ने यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखं पितामहस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार वृक्षामयजुरेव च गतिर्भर्ता प्रभु साक्षी निवासं शरणं शरत् प्रभव प्रलयस्थानं निदानं बीजमव्ययं तपाम्यहमहं वर्षं निगृह्णामि विसृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्यमां सोमपाभूतपापा यज्ञैर्निष्ठ स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकाम् अश्नन्ति दिव्यान् दिवि देवभोगान्। हरे कृष्ण। हरे कृष्ण।